संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। सर्वप्रथमम् आत्मानं परिचयम् अहं प्रस्तौमि। मम नाम रमाकान्त पाण्डेयः। अहं वाराणसीतः समागतोऽस्मि। मम कार्यक्षेत्रं काश्यां काशीहिन्दूविश्वविद्यालयः विद्यते। तत्र संस्कृतविद्याधर्मविज्ञानसंकाये कश्चन विशिष्टः विभागः व्याकरणविभागः वर्तते। तस्मिन् विभागे अहं व्याकरणप्राध्यापकपदे नियुक्तोऽस्मि। तत्र व्याकरणविषयम् अध्यापयामि। अत्र अस्माभिः सर्वैः पठनीयमस्ति वैयाकरणभूषणसारम् अधिकृत्य मीमांसकवैयाकरणयोर्मध्ये यः आक्षेपविक्षेपः प्रश्नोत्तरं विद्यते तत्सर्वम् अत्र पठनीयं विद्यते। विशेषतः वैयाकरणैः धातोः व्यापारवाचित्वं स्वीकुर्वन्ति। मीमांसकः अङ्गीकरोति आख्यातः आख्यातार्थः व्यापारः फलमात्रं धात्वर्थः इति। तत्र अस्मिन् क्रमे सूचीकटाः न्यायेन पुनः व्यापारस्य धातुवाच्यत्वं प्रसाधनीयं, फलस्यापि धातुवाच्यत्वं प्रसाध्यम् इति विषये तत्र अस्माकम् अध्यापनमत्र भवति। विशेषतः भूषणग्रन्थे एकं वाक्यम् आगतं, येन वाक्येन तावद् प्रभाकरमतस्य उपस्थापनं, वैयाकरणैः तस्य मतस्य निरसनं तावत् क्रियते। प्रभाकरैः लडाद्यन्ते भावनायाः अवाच्यत्वमिति उक्तं। तर्हि लडाद्यन्ते भावनायाः अवाच्यत्वं यत् प्रभाकरेण उक्तं तस्य वाक्यस्य तात्पर्यं किमस्ति इति सर्वैः तावद् अध्येयं विद्यते। तत्र लडाद्यन्ते इत्यस्य अर्थः कः? कैश्चित् विद्वद्भिः अत्र तद्गुणसंविज्ञानो बहुव्रीहिः स्वीक्रियते, कैश्चिच्च विद्वद्भिः अतद्गुणसंविज्ञानो बहुव्रीहिः स्वीक्रियते। तर्हि तद्गुणसंविज्ञाने बहुव्रीहौ लडादिः अन्ते यस्यसौ लडाद्यन्तः तस्मिन् लडाद्यन्ते इति विग्रहो विद्यते। एतस्मिन् विग्रहे तद्गुणसंविज्ञाने कः अर्थः लडाद्यन्ते इत्यस्य आगच्छति। तर्हि तद्गुणसंविज्ञानत्वं नाम तस्य गुणाः संविज्ञायन्ते यत्र बहुव्रीहौ असौ बहुव्रीहिः तद्गुणसंविज्ञानो बहुव्रीहिः। तस्य इत्यत्र तत्पदेन अन्नपदार्थः गृहीतव्यः। तर्हि अन्नपदार्थे समस्यमानपदार्थानाम् अन्वयः यदि भवति तस्य ज्ञानम् एकपदार्थान्वयित्वेन क्रियायां भवति तदा अवश्यं सः बहुव्रीहिः तद्गुणसंविज्ञानो बहुव्रीहिः भवति। अत्र लडाद्यन्ते इति लडादिः अन्ते यस्य एवं विग्रहे तर्हि अन्नपदार्थः तत्र समुदायः पचतीति, तस्मिन् समुदायरूपे अर्थे पचति इत्याकारक समुदायरूपे अर्थे पचेत् इत्याकारक समुदायरूपे अर्थे समस्तमानपदार्थस्य लडादेः अन्वयः तावत् ज्ञायते। तद् लडादिविशिष्टः अन्नपदार्थः गृहीतव्यो भवति तद्गुणसंविज्ञान बहुव्रीहिणा। तस्मात् लडादिः लडाद्यन्ते इत्यस्य अर्थः पचति भवति इत्यादौ। तर्हि पचति भवति इत्यादौ भावनायाः अवाच्यत्वं प्रभाकरैः तावत् प्रतिपाद्यते इति एकः पक्षः तावदागच्छति। यैः कैश्चित् तद्गुणसंविज्ञानो बहुव्रीहिः स्वीक्रियते। किन्तु वैयाकरणसम्प्रदायेषु केचन एवंभूताः अपि भवन्ति यैः तद्गुणसंविज्ञानो बहुव्रीहिः नाङ्गीक्रियते, अपि तु अत्र लडाद्यन्ते इत्यत्र अतद्गुणसंविज्ञानो बहुव्रीहिः स्वीक्रियते। अतद्गुणसंविज्ञानो इत्यस्य अर्थः तस्य अन्नपदार्थस्य गुणाः विशेषणानि यत्र नान्वीयन्ते अन्वयित्वेन न ज्ञायन्ते यस्मिन् बहुव्रीहौ
सः बहुव्रीहिः अतद्गुणसंविज्ञानो बहुव्रीहिः। तर्हि अन्नपदार्थे समुदाये लणादिः इत्यस्य अन्वयः अन्वयित्वेन ज्ञानं वा न भवति, तदा लणाद्यन्ते इत्यस्य अर्थः तावत् धातुः भवति, लणाद्यन्ते इत्यस्य अर्थः धातौ इति भवति। तर्हि केषाञ्चित् मते धातौ इत्यर्थः, केषाञ्चित् मते पचति भवति इत्यर्थः इति अर्थद्वयं बहुव्रीहिणा आगच्छति। कः अर्थः स्वीकर्तव्यः इति विचारः अस्माभिः अस्मिन् क्रमे कर्तव्यः। तर्हि यदि लणाद्यन्ते इत्यस्य अर्थः तद्गुणसंविज्ञानो बहुव्रीहिः क्रियते तदा पचति भवति इति भवति, किन्तु पचति भवति इत्यत्र भावनायाः अवाच्यत्वं प्रभाकरस्य तात्पर्यं। तर्हि यदि भावना धातुवाच्या नास्ति आख्यातवाच्यापि नास्ति तर्हि भवति पचति इत्यादौ भावनायाः प्रतीतिः कथं सम्भवति इति प्रभाकरमतम् अवश्यं सावधानेन विचारणीयं। तर्हि प्रभाकरः कथयति लणाद्यन्ते भावना न प्रकृतिवाच्या न वा प्रत्ययवाच्या भवति, अपि तु भावना आक्षेपलभ्या भवति। यथा कृदादिषु, कृदादीयस्थले पाचकः इत्यत्र कृदादीयस्थले प्रभाकराणां किञ्च मीमांसकानां सर्वेषामपि मते पचधात्वर्थः फलं कृतप्रत्यार्थः कर्ता इति। तर्हि भावनायाः प्रतीतिः तत्र कथं भवति कृदादिषु? तदा सर्वैः मीमांसकैः एवमुच्यते, कृदादिषु तावत् अणुबुलप्रत्यार्थेन कर्त्रा तत्र भावनायाः आक्षेपो भवति, तस्याम् आक्षिप्तायां भावनायां तावद् धात्वर्थफलस्य अन्वयः भवति। तर्हि विक्लित्यनुकूला या भावना तदाश्रयः पाचकः इति एवं रीत्या कृदादिषु स्थलेषु प्रभाकरादिभिः मीमांसकैः बोधः यथा क्रियते तदनुसारं प्रभाकरः केवलं मीमांसकेषु एवं मनुते यत् पचति इत्यादौ भावना न आख्यातलभ्या न वा भावना धातुलभ्या, अपि तु कृदादिवत् भावना आक्षेपलभ्या। अतएव लणाद्यन्ते इत्यस्य विशेषस्य शब्दस्य उपादानं प्रभाकरैः तावत् क्रियते। किन्तु सत्यम् इदं मतं सत्यमस्ति यत् प्रभाकरः तावद् पचति स्थले प्रकृतिवाच्यत्वं भावनायाः प्रत्ययवाच्यत्वं वा भावनायाः नाङ्गीक्रियते। किन्तु यदि वयं तद्गुणसंविज्ञानो बहुव्रीहिः स्वीक्रियते तदा कौण्डभट्टस्य या प्रतिज्ञा तया सह विरोधः प्रकरणविरोधश्च आगच्छति। प्रतिज्ञाविरोधः कथम् आगच्छति? कौण्डभट्टेन धात्वर्थं निरूपयितुं प्रतिज्ञा कृता, तर्हि धातोः अर्थः इदानीं निरूपणीयः। प्रकरणं धात्वर्थस्य प्रचलति। यदि धात्वर्थ प्रकरणं परित्यज्य तिङन्तप्रकरणस्य तिङन्तस्य समग्रस्य भागस्य निरूपणं क्रियते, समग्रस्यापि तिङन्तस्य अर्थनिरूपणं क्रियते, तदा प्रकरणविरोधः प्राप्तः, प्रतिज्ञाविरोधश्च प्राप्तः। अतः प्रतिज्ञाविरोधभिया प्रकरणविरोधभिया सर्वैरपि दर्पणकारादिभिराचार्यैः अतद्गुणसंविज्ञानो बहुव्रीहिः स्वीकृतः। तस्य अर्थः तावद् धातौ। अतएव तैः पचति इत्युदाहरणं न दत्तं, पचेति यजेति इत्युदाहरणं दत्तं। तेन उदाहरणेनापि इदं ध्वन्यते यत् लणाद्यन्ते इत्यस्य अर्थः धातौ इति। तस्मात् धातौ प्रभाकरमते व्यापारः अर्थः न विद्यते, भावना अर्थः न विद्यते। किन्तु धातुवाच्यत्वं भावनायाः अवश्यम् अङ्गीकर्तव्यं। तदर्थं पुनः कौण्डभट्टः प्रयतते। व्यापारो भावना, सैव उत्पादना, सैव च क्रिया, क्रियों अकर्मकतापत्ते न हि यत्नोर्थ इष्यते इति कारिकामाध्यमेन। यदि धातुवाच्यत्वं भावनायाः न स्वीक्रियते, फलमात्रं धात्वर्थः अङ्गीक्रियते, तदा क्रियों अकर्मकतापत्तेः न हि यत्नोर्थ इष्यते, फलस्थानीयत्वेन फलमात्रं धात्वर्थः नाङ्गीकर्तव्यः इति तैः दूषणं दीयते। तस्य उपपादनम् अस्माभिः ध्यानेन करणीयं। भवन्तः सर्वे पठन्तु। तत्र विशेषतः इदं गेयं
व्यापारो भावना सैव उत्पादना सैव च क्रिया इति प्रथमेन वाक्येन प्रथमार्धेन प्रथमांशेन वा अस्माभिः धात्वर्थः व्यापारः उच्यते, मीमांसकैः आख्यातार्थः भावना उच्यते। तर्हि भावनाव्यापारयोः उत्पादनाव्यापारयोः क्रिया भावना उत्पादनाव्यापारयोः कश्चन भेदः अर्थे नास्ति इति द्योतयितुं सर्वेषां पर्यायभूतानां पदानाम् उपन्यासः प्रथमार्धे प्रथमवाक्ये कौण्डभट्टेन कृतमिति। व्यापारो भावना सैव उत्पादना सैव च क्रिया इति रीत्या सर्वेषां भावनादिपदानां व्यापारार्थकत्वम् इति द्योतयितुं तत्र एवं विलक्षणं वाक्यं तैः प्रोक्तं। तत्र सामान्यतया आदौ व्यापारस्य उपादानं तैः कृतं। व्यापारो भावना इत्यत्र व्यापारस्य उपादानं कृतं सामान्येन। तर्हि तदर्थमेव व्यापारम् उद्दिश्य सामान्यतया व्यापारं भूतकारत्वेन प्रतीयमानानां व्यापाराणाम् उद्देश्यं कृत्वा उत्पादना भावना क्रिया इत्यादि विधेयत्वेन उपन्यासः तैः कृतः। तर्हि व्यापारस्य सामान्यरूपस्य व्यापारस्य उपादानं तु एतदर्थं तावत् तैः क्रियते यत् व्यापारत्वेन व्यापारस्य प्रतीतिः न भवति, भूतकारत्वतः संतापनत्व यत्नत्वादिरूपेण व्यापाराणां प्रतीतिः इति बोधयितुं तावत् सामान्येन व्यापारस्य आदौ उपादानं विद्यते। तत्र फलमात्रं धात्वर्थः स्वीक्रियते, व्यापारः भावना वा आख्यातार्थः स्वीक्रियते, भावनायाः धातुवाच्यत्वं नाङ्गीक्रियते, तदा क्रियो अकर्मकतापत्तेः न हि यत्नोऽर्थीष्यते इति दोषत्वेन तैः उपादानं कृतं। तत्र प्रथमम् इदं विचार्यं यत् व्यापारः यः धातुवाच्यः विद्यते तस्य धातुवाच्यव्यापारस्य साधने प्रबला युक्तिः का विद्यते इति। सर्वप्रथमं वैयाकरणः तावत् कथयति, पचतीति पदस्य विवरणं विद्यते, पच धातोः विवरणं विद्यते, पाकम् उत्पादयति इति। पाकम् उत्पादयति इति पच धातोः विवरणं। भवन्तः सर्वे जानन्तु पठन्तु यत् विवरणविव्रियमाणयोः समानार्थकता भवति। अस्ति अयं सार्वजनीनः अयं सिद्धान्तः विवरणविव्रियमाणयोः समानार्थकत्वनियमः। तर्हि विव्रियमाणं पचतीति धातुः विव्रियमाणः विद्यते, विवरणं कस्य विद्यते, पाकमुत्पादयति धातोः। तर्हि पाकमुत्पादयति इत्यस्य अर्थः विकृत्यनुकूला उत्पादना, फलानुकूला भावना। यदि विवरणेन फलानुकूला भावना आगच्छति तर्हि विव्रियमाणस्यापि फलानुकूला भावना इति अर्थः स्वीकर्तव्यः। तस्मात् विवरणविव्रियमाणयोः समानार्थकत्वनियमात् पचधातोः व्यापारवाचकत्वम् अवश्यं स्वीकर्तव्यम्। एवं रीत्या तत्र प्रथमं वैयाकरणैः युक्तिः तावत् प्रदीयते मीमांसकान् प्रति। विवरणविव्रियमाणयोः समानार्थकत्वनियमात् धातोः अर्थः न केवलं फलम् अपितु व्यापारोऽपि धात्वर्थः। यदस्माभिः लडाद्यन्ते भावनायाः अवाच्यत्वविमर्शः इति शीर्षकम् आश्रित्य वयं पठामः। सर्वप्रथमम् इदं विज्ञेयं यत् विवरणं सर्वथा अर्थनिश्चायकं भवति न वा। यदि विवरणम् अर्थनिश्चायकं भवति तदा तत्रापि युक्तिः का विद्यते यद् विवरणम् अर्थनिश्चायकं। कैश्चिदुच्येत न केवलेन विवरणेन तावदस्माभिः एवं स्वीकर्तुं शक्यं यद् धातोः विवरणं तावत् पाकमुत्पादयति, पाकमुत्पादयति इति विवरणेन तावत् धात्वर्थः भावना इति न स्वीकर्तव्यः इति। विवरणं तावत् न अर्थनिश्चायकं यदि कैश्चित् उच्येत तदा किम् उत्तरं प्रदेयं। विवरणेनापि विव्रियमाणस्य अर्थनिश्चायकत्वं तत्र अस्माभिः अध्यापितं। तर्हि सिद्धान्तः अस्माकमस्ति विवरणविव्रियमाणयोः समानार्थकत्वं। कैश्चित् पचति इत्येतद् पदघटक पच इत्यस्य विवरणं करोति पाकम् उत्पादयति। पाकमुत्पादयति इति विवरणेन तावद् विकृत्यनुकूला उत्पादना भावना व्यापारो वा इत्यर्थः विवरणेन आगच्छति।
तस्मात् बिभ्रियमाणस्यापि पचधातुः अर्थः विकृत्यनुकूलव्यापारः इति रीत्यापि प्रभाकर्मतस्य निरासः भवति। विवरणेन सिद्ध्यति तावद् फलानुकूलव्यापारः धात्वर्थः इति सिद्ध्यति। किन्तु सर्वैः एवम् अध्येयं यद् विवरणं तावद् यथा धातोः व्यापारवाचकत्वे साधकं तथैव व्यापारस्य आख्यातवाचकत्वेपि साधकं भविष्यति। यतोहि विवरणम् एवमपि कर्तुं शक्यं यत् पचति इत्यस्य विवरणं पाकं करोति इति। पचि इत्यस्य विवरणं पाकं, ति इत्यस्य विवरणं करोति। यत्नार्थक करोति न विवरणात् विव्रियमाणस्य आख्यातस्य भावनावाचकत्वं स्वीकार्यं भवति। यतोहि आख्यातस्य विवरणं तावद् आगच्छति करोतीति। करोति इत्यत्र क्री धातुः तावत् यत्ने अर्थे विद्यते। यत्नः तावत् कृतिः भावना वा। तर्हि आख्यातस्य विवरणं भवति क्री धातुना। तद्धातुना विवरणेन आख्यातस्य कृतिवाच्यत्वम् आख्यातस्य भावनावाचकत्वं वा सुतरां सिद्ध्यति। अतः न हि विवरणेन एवं वक्तुं शक्यं यत् पाकम् उत्पादयति इति विवरणेन यथा फलानुकूलव्यापारः धात्वर्थः सिद्ध्यति तथैव पचतीति आख्यातविवरणेन पाकानुकूला भावना इत्यर्थे फलमात्रं धात्वर्थः आख्यातार्थश्च कृतिः भावना वा इति विवरणेनापि सिद्ध्यति। अतः विवरणम् अर्थनिर्णायकं नास्ति इति मीमांसकानां तत्र कथनं विद्यते। किन्तु विवरणं बिभ्रियमाणस्य अर्थनिश्चायकम् इत्यत्रापि किं बीजं यदि कैश्चित् उच्येत तदा अस्माभिः किं पठनीयं भवति। तदा अवश्यं सर्वैः ध्येयं यत् शक्तिगृहं व्याकरणोपमानो कोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इयं तत्र कारिका विद्यते। इदं पद्यमस्ति। प्रायः बहुषु व्याकरणादि न्यायादि ग्रन्थेषु सन्दर्भतया इदं पद्यं प्राप्यते। एतस्य पद्यस्य इदमेव तात्पर्यं शक्तिग्राहकतत्त्वानि कानि सन्ति कैश्च उपायैः तत्तत्पदस्य शक्तिग्रहो भवति। तर्हि प्रथमं शक्तिग्राहकं तत्त्वं व्याकरणं विद्यते। व्याकरणेन तत्तत् पारिभाषिकानां पदानां शक्तिग्रहः सर्वैः क्रियते। यस्मिन्नर्थे यस्य पदस्य शक्तिं ग्राहयति यद्यत् सूत्रं तदनुसारं तस्य पदस्य सहसा एव अर्थः सर्वैरेव अभ्युपेयते। यथा पारिभाषिकं पदं वृद्धिपदं तस्य आदैचर्थे वृद्धिनादै सूत्रमिति शक्तिं ग्राहयति। तस्मात् सर्वैरेव दार्शनिकैः वैयाकरणैश्च वृद्धिपदस्य आदैच एव अर्थः बोध्यते। तथा तस्मात् व्याकरणम् एकं विशिष्टं शक्तिग्राहकं तत्त्वम्। उपमानेनापि शक्तिग्रहो भवति। यथा गौरीगवयः कश्चित् गां जानाति गवयवन् न जानाति इति पृच्छति चेत् गवयवः कीदृशः तदा कश्चित् वक्ति गौः इव गवयवः भवति। तर्हि उपमानेन गोपदस्य शक्तिज्ञानं गोपदस्य शक्तिगृहः गौरीव इत्यस्मिन्नर्थे सञ्जातः। तस्मात् उपमानेनापि गवयपदस्य शक्तिग्रहो जातः। कोशादपि शक्तिग्रहो भवति। आप्तवाक्यात् शक्तिग्रहो भवति। व्यवहारतः अपि शक्तिग्रहो भवति। व्यवहारः शक्तिग्राहकेषु उपायेषु शिरोमणिः व्यवहारः विद्यते। लोकव्यवहारात् सर्वप्राथम्येन तावत् शक्तिग्रहः अस्माभिः सर्वैरेव स्वीक्रियते। प्रयोजकवृद्धव्यवहारबलेन तत्र शक्तिग्रहः सर्वैरेव क्रियते। एवमेव बिभ्रतेः कोशाप्तवाक्याद् व्यवहारतः विवृतेनापि शक्तिग्रहो भवति। विवृतम् इत्यस्य अर्थः विवरणेनापि शक्तिग्रहः भवति। शक्तिग्राहकेषु उपायेषु विवरणमपि तत्र एकम् उपायभूतं तत्त्वं तेनापि उपायेन शक्तिग्रहः। तस्मात् आख्यातस्य अर्थः भावना धातोः अर्थः भावना यदि विवरणेन शक्तिगृहः कर्तुं न शक्यं। कथं
शक्तिगृहः कर्तुं न शक्यः कथमिति विवरणं द्विविधं प्राप्तं भवति। पाकं करोति इत्यपि विवरणं, पाकम् उत्पादयति इत्यपि विवरणम्। अतः विवरणेन तत्र शक्तिगृहः एतत् पदम् अस्मिन्नर्थे शक्तम् इत्याकारकं शक्तिग्रहभूतं तत्त्वं ज्ञातुम् अशक्यं। तस्मात् भावना धातुवाच्या विद्यते इत्यत्र युक्त्यन्तरं किमपि देयं येन प्रभाकरमतस्य निरासः स्यात्। तदा लक्ष्यं दीयते वैयाकरणैः। यत् भावनायाः धातुवाच्यत्वं नाङ्गीक्रियते, धातोः भावनावाचकत्वं नाभ्युपेयते, तदा एकं लक्ष्यं तावत् सिद्धं न भविष्यति। तच्च लक्ष्यं किं? कौण्डभट्टः महता समारम्भेण लक्ष्यम् उपस्थापयति। घटं भावयति इत्यत्र इव घटं भवतीति प्रयोगापत्तिः। यदि व्यापारस्य धातुवाच्यत्वं न स्यात्, आख्यातवाच्यत्वं स्यात्, कथमिति? तदा साधयति। घटं भावयति इत्यत्र भूधातुः अकर्मको विद्यते, तस्य अर्थः सत्ता। भवतां मते, मीमांसकानां मते उत्पत्तिः सत्ता स्थितिर्वा धातूनाम् अनेकार्थत्वेन क्वचित् उत्पत्तिः, क्वचित् स्थितिः, क्वचित् सत्ता। तर्हि घटं भावयति इत्यत्र उत्पत्तिः भूधात्वर्थः, फलमात्रं धात्वर्थः इति सिद्धान्तवादिनां मते उत्पत्तिरूपः धात्वर्थः भूधातोः। ततः इणिच् प्रत्ययः आगतः, तस्य अर्थः व्यापारः। सः व्यापारः प्रयोजकवृत्तिव्यापारः। घटः भवति, देवदत्तः प्रेरयति इति देवदत्तः घटं भावयति इति विवरणं व्याख्यानं विद्यते। तत्र इणिच् प्रत्ययस्य अर्थः व्यापारः, धातोः अर्थः उत्पत्तिः। देवदत्तः घटं भावयति इत्यत्र व्यापारः देवदत्ते तिष्ठति, उत्पत्तिरूपं फलं घटे तिष्ठति। तस्मात् व्यापारप्रयोज्य उत्पत्तिरूपफलाश्रयत्वेन कर्तुरीप्सिततमं कर्मिति सूत्रेण घटस्य कर्मसंज्ञा सिद्ध्यति। येन कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया आगच्छति। तस्मात् घटं भावयति देवदत्तः इति वाक्यं सुसम्पन्नं भवति। यथा तथैव यदि उत्पत्तिमात्रं फलमात्रम् उत्पत्तिभूतं फलमात्रं धात्वर्थः मीमांसकैः अङ्गीक्रियत, तदा यथा उत्पत्त्याश्रयता घटं भावयति इत्यत्र घटस्य, तथैव अविशेषात् सामान्यतया उत्पत्त्याश्रयता घटो भवति इत्यत्रापि घटे उत्पत्त्याश्रयता अस्ति। कथं? घटो भवति इत्यत्र भूधातोः अर्थः उत्पत्तिः। तर्हि आख्यातार्थः भवतां मते कृतिः भावना वा? तर्हि भावना प्रयोज्या उत्पत्तिः तत्र घटे अस्त्येव। यथा घटं भावयति इत्यत्र प्रकृतधातुपात्रप्रधानीभूत व्यापार प्रयोज्य फलाश्रयत्वेन कर्मत्वं घटस्य उत्पत्त्याश्रयत्वेन, तथैव घटो भवति इत्यत्रापि उत्पत्त्याश्रयत्वेन व्यापार प्रयोज्य उत्पत्त्याश्रय आख्यातवाच्य व्यापार प्रयोज्य उत्पत्त्याश्रयत्वेन घटो भवति घटस्यापि कर्मत्वं दुरुद्धरम्। तस्मात् घटं भावयति इतिवत् घटो भवति इति प्रयोगापत्तिः। यदि केवलं फलमात्रं धात्वर्थः स्वीक्रियते, अतः फलमात्रं धात्वर्थः नाङ्गीकर्तव्यः। प्रभाकरैः यत् स्वीक्रियते फलमात्रं धात्वर्थः, अन्यैरपि मीमांसकैः यत् स्वीक्रियते फलमात्रं धात्वर्थः, स सिद्धान्तः सर्वथा त्याज्यः निरसनीयः सिद्धान्तः नाङ्गीकर्तव्यः। यतोहि घटो भवति इति लक्ष्यस्य हानिः तावत् प्राप्ता भवति। यदि उच्यते भवतां मते व्यापार स्वीकुर्वतां मते यः व्यापारस्य धातुवाच्यत्वम् अङ्गीकरोति तेषां मते घटो भवति इत्यस्य दोषनिवारणं कथं भविष्यति? तदा वक्तव्यं यदस्माकं मते न केवलं घटं भावयति इत्यत्र घटो भवति इत्यत्र दोषः। कथम्? अस्माकं मते उत्पत्तिमात्रं धात्वर्थः नास्ति। सर्वेषां धातूनाम् अकर्मको वा स्यात् सकर्मकः वा स्यात् सर्वेषां धातूनां फलानुकूलव्यापारः इति अस्माभिः प्रतिज्ञा कृता। तस्मात् भूधातोः अर्थः उत्पत्त्यनुकूलव्यापारः। तदनन्तरं धातोः उत्तरम् इणिच् प्रत्ययः आगच्छति, तस्य अर्थः व्यापारः प्रयोजकवृत्तिव्यापारः। तस्मात् भावयति इत्यत्र भावि धातोः अर्थः उत्पत्त्यनुकूलव्यापारानुकूलव्यापारः धात्वर्थः। तर्हि अन्तिमव्यापारप्रयोज्य यः प्रथमव्यापारः सः व्यापाराश्रयः घटः विद्यते, तच्च व्यापारः स च व्यापारः अन्तिमव्यापारप्रयोज्यत्वेन फलं विद्यते,
तस्मात् व्यापार रूप फलाश्रयत्वेन तस्य कर्म संज्ञा भवति अस्माकं मते। देवदत्तः घटं भावयति वाक्यं सुसंपन्नं भवति, किन्तु घटो भवति इत्यत्र इणिच् प्रत्ययः नास्ति, केवलं भूधातुः। तस्मात् भूधातुना उत्पत्त्यनुकूल व्यापारमात्रमर्थः अस्माकं मते। तर्हि उत्पत्त्याश्रयत्वेन व्यापारजन्य उत्पत्तिरूप फलाश्रयत्वेन च घटस्य कर्मत्वं प्राप्तं, किन्तु व्यापाराश्रयत्वेन कर्तृत्वमपि प्राप्तं भवति। तस्मात् परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधात् घटो भवति इत्यत्र घटस्य कर्मसंज्ञा न भवति अस्माकं मते। परत्वेन कर्तृसंज्ञेयु भवति, विभक्तीनाम् उपजीव्यत्वं संज्ञासु विद्यते। तस्मात् कर्तृसंज्ञाम् उपजीव्य तत्र प्रथमा विभक्तिः आगच्छति, तस्मात् सिद्ध्यति घटो भवति इति वाक्यम् अस्माकं मते। एवञ्च सर्वेषां धातूनां फलमात्रं धात्वर्थः नाङ्गीकर्तव्यः। फलानुकूलव्यापारः अयमेव सिद्धान्तः सर्वैरपि स्वीकर्तव्यः, अन्यथा घटो भवति इत्यत्र घटं भवति इति प्रयोगापत्तिः दुरुद्धरा स्यात् इति मया अध्यापितं, श्रीमद्भिः च श्रुतं। किन्तु पुनः विवेचनीयं भवति यत् कैश्चिदुच्येत अस्माकं मतेपि कर्तृसंज्ञा प्राप्ता, अस्माकं मतेपि कर्तृसंज्ञया कर्मसंज्ञायाः बाधो भविष्यति अस्माकं पदेन मीमांसकानामिति ग्रहणं। तर्हि मीमांसकैरपि एवम् उच्येत, यदि अस्माकं मतेपि परया कर्तृसंज्ञा कर्मसंज्ञायाः बाधः, तर्हि घटो भवति अस्माकं मतेपि प्रयोगः स्यादेव। घटं भवति इति प्रयोगः न प्राप्तः, तस्मात् नाङ्गीकर्तव्यः अस्माभिः। धातोः व्यापारवाचकत्वं भावनावाचकत्वं वा कथमुच्यते? यदि एवम् आक्षेपः कदाचित् अस्माकं पुरतः आगच्छति तदा तस्य निराकरणम् अस्माभिः करणीयं भवति। तच्च इत्थं भविष्यति यत् भवतां मते किन्नाम कर्तृत्वमिति विचारः कर्तव्यः। कथं? भवद्भिः आख्यातस्य अर्थः कृतिः भावना वा अङ्गीक्रियते, तर्हि यदि कृत्याश्रयत्वं कर्तृत्वम् अङ्गीक्रियते तर्हि घटादौ तस्य बाधः विद्यते अचेतनत्वात्। यदि कारकचक्रप्रयोक्तृत्वं कर्तृत्वं श्रीमद्भिः स्वीक्रियते तर्हि कारकचक्रस्य समग्रस्यापि कारकस्य प्रयोक्तृत्वं प्रयोजकत्वं केवलं चेतने एव अस्माभिः अवलोक्यते। घटादौ तस्य असम्भवात् अचेतनत्वेन तत्र कर्तृसंज्ञा न प्राप्ता। तस्मात् मीमांसकानां मते व्यापारस्य धातुवाच्यत्वाभावात् किमपि अनुगमकं किमपि निष्कृष्टं कर्तृलक्षणं न प्राप्तं भवति। यदि केवलं व्यापाराश्रयत्वम् उच्यते तर्हि अव्यावर्तकत्वं, सर्वस्यापि व्यापाराश्रयत्वं, सर्वाणि कारकाणि व्यापारं जनयन्त्येव, अतः व्यापाराश्रयत्वं सर्वेष्वपि कारकेषु सत्वात् इदं लक्षणं सर्वथा व्यभिचार अवारकं सर्वत्र प्राप्तं, सर्वत्र सत्वात् इदं लक्षणमपि न समीचीनं। तस्मात् भवतां मीमांसकानां प्रभाकरादीनां मते कर्तृत्वस्य कारकस्य किमपि निष्कृष्टं लक्षणं प्राप्तं न भवति। येन भवद्भिः उच्येत यत् परया कर्तृसंज्ञया कर्मसंज्ञायाः बाधा स्यात्। तस्मात् अवश्यं श्रीमतां मीमांसकानां मते तत्र घटं भावयति यथा कर्मत्वं, कर्मघटितं तावद् वाक्यप्रयोगः, कर्मघटितः वाक्यप्रयोगः, तथैव कर्मघटितः वाक्यप्रयोगः घटो भवति इत्यपि स्यात्। तस्मात् अवश्यं धातोः व्यापारवाचकत्वं तैः अभ्युपेयमेव। किञ्च न केवलम् इदमेव दूषणम्, अन्यदपि दूषणं तत्र अस्माकं मनसि आगच्छति। यत् दूषणं भवतां पुरतः उपस्थापयामः। शृण्वन्तु, यदि केवलं फलमात्रं धात्वर्थः अङ्गीक्रियते तर्हि क्रियो अकर्मकतापत्तेः न हि यत्नोऽर्थीष्यते इत्यपि दोषः स्यात्। कथमिति? यतोहि यदि यत्नमात्रं फलमात् यत्नपदेन तावत् फलमङ्गीक्रियते, फलस्थानीयत्वेन यत्नः अत्र गृहीतो विद्यते। फलमात्रं धात्वर्थः अङ्गीक्रियते, यथा यति प्रयत्ने इत्यस्य धातोः यत्नमात्रमर्थः सः धातुः अकर्मकः, तथैव डुक्रीकरणे करणमित्यस्य अर्थः यत्नः, फलमात्रं धात्वर्थः व्यापारः धातोः अर्थः एव नास्ति भवतां मते। तर्हि यत्नस्य उभयत्र सत्वात् सामान्यतया यत्नरूपस्य अर्थस्य वाचकत्वात् यथा यति प्रयत्ने इति अयं धातुः अकर्मकः, तथैव डुक्रीकरणे इत्यस्यापि अकर्मकतापत्तिः। तस्मात् न हि यत्नोऽर्थः इष्यते, यत्नमात्रमर्थः इष्यते, अर्थात् यत्नशब्दस्य अर्थः फलमिति।
फलमात्रमर्थः नास्त्रीयते इति अन्यथा क्रियो अकर्मकता प्रत्ययः अर्थात क्री धातोः अकर्मकत्वं स्यात् यति प्रयत्ने इतिवत्। तस्मात् अवश्यम् अस्माभिः एवं स्वीकार्यं यत् यत्नमात्रं फलमात्रं धात्वर्थः नास्ति। फलव्यापारयोः तत्र उभयोः धातु वाच्यत्वं स्वीकार्यम् इति अस्माकं सिद्धान्तः। किंच न केवलं क्रियो अकर्मकतापत्तेः न हि यत्नोऽर्थिष्यते इति एवम् अर्थः स्यात्, एवम् अर्थे कृते सर्वत्र अकर्मकत्वं स्यात्, किन्तु सकर्मकत्व अकर्मकत्व रूपा या व्यवस्था अत्यंतं प्राचीना लोक प्रसिद्धा सर्वजनीना सर्वानुभव सिद्धा या व्यवस्था लोके प्रचलिता शास्त्रे प्रथिता सा व्यवस्था केवलं फलस्य धात्वर्थत्व स्वीकारे उच्छिन्ना स्यात् विच्छिन्ना स्यात् सा व्यवस्था इति। कथं यदि व्यापारः धातुवाच्यः नास्तीति प्रभाकरीयः मीमांसकीयः इन सिद्धान्तः अंगीक्रियत तदा सर्वेषां धातूनां फलवाचकत्वेन सकर्मकत्वापत्तिः सर्वेपि धातवः फलं प्रतिपादयन्ति भवतां मते तर्हि सर्वत्रापि सकर्मकत्वमेव धातूनां स्यात् अकर्मकत्व व्यवस्था न स्यात्। यदि फलवाचकत्वम् अकर्मकत्वम् इति लक्षणं क्रियते तदा सर्वेषां धातूनाम् अकर्मकत्वम् आगच्छेत्। यदि फलवाचकत्वं सकर्मकत्वम् इति लक्षणं क्रियते तदा सर्वेषां धातूनां सकर्मकत्वम् आगच्छेत् इति रीत्या यः सकर्मकत्व अकर्मकत्व विभागः लोक प्रसिद्धः सर्वानुभव सिद्धः विद्यते तस्य विभागस्य सर्वथा हानिः स्यात्। अतः अवश्यं तावद् न केवलं फलमात्रं धात्वर्थः अंगीकर्तव्यः यतो हि सकर्मकस्य धातोः लक्षणम् अस्माकं मते विद्यते स्वार्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वं स्वार्थ फल समानाधिकरण व्यापारवाचकत्वम् अकर्मकत्वम् इति लक्षणं व्याकरणमते सकर्मकस्य अकर्मकस्य धातोः तत्र व्यवस्थितं विद्यते। समन्वयः अस्माभिः कर्तव्यः। स्वार्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वम् अत्र स्वपदेन धातुः अंगीक्रियते। तस्य धातोः यः अर्थः फलं यश्च अर्थः व्यापारः उभयोः वैयधिकरणं चेत् तदा तादृशस्य फल व्यधिकरण व्यापारवाचकस्य धातोः सकर्मकत्वम् अस्माभिः स्वीक्रियते। यदि व्यापारः धात्वर्थः एव न स्यात् तर्हि स्वार्थ फल व्यधिकरण स्वपदेन धातुः तस्य अर्थः फल व्यापारः उभयोरपि गृहीतव्यः उभयोरपि ग्रहणं कर्तव्यम् इति स्वार्थत्वं तत्र व्यापारे न स्यात् तदा तद्वाचकत्वेन तद्वाचकत्वं धातौ न स्यात्। तस्मात् धातोः सकर्मकत्वं न स्यात्। फल व्यधिकरण व्यापार वाचकता धातौ न स्यात्। फलमात्रवाचकत्वं धातौ स्यात्। व्यापार वाचकत्वं धातौ न स्यात्। तस्मात् अयं धातुः सकर्मकः अयं धातुः अकर्मकः इति व्यवहारः दुस्सकः स्यात्। व्यवहारासंभवेन तत्र कुत्र भावे लकारः कर्तव्यः अकर्मकेभ्यः धातुभ्यः कुत्र च कर्मणि कर्तरि च लकारः प्रत्ययः वा कर्तव्यः सकर्मकेभ्यः धातुभ्यः इति या व्यवस्था विद्यते लक्ष्य व्यवस्था विद्यते प्रयोग व्यवस्था विद्यते जगतः सर्वस्याः व्यवस्थायाः उच्छेदः भवतां मते आपतति। तस्मात् अयं सिद्धान्तः सर्वथा अस्माभिः परित्यज्यते। एवमेव यदि एवम् उच्यते सकर्मकान् सर्वान् धातून् संकलय्य बुद्धौ तदन्यतमत्वं सकर्मकत्वं तदभिन्नत्वम् अकर्मकत्वं यदि एवं लक्षणमपि भवद्भिः क्रियते तत्रापि दोषः। यतो हि अन्यतम शब्दस्य प्रवेशः आगतः अन्यतम पदार्थे सर्वस्यापि जगतः प्रवेशात् अत्यन्तं गौरवं विद्यते। तस्मात् सर्वान् सकर्मकधातून् बुद्धौ संकलय्य एवं रीत्या लक्षणमपि कर्तुं न शक्यते। तस्मात् अवश्यं सकर्मकत्व अकर्मकत्व व्यवस्था करणार्थं प्रभाकरमतं त्याज्यं मीमांसकादीनां मतं त्याज्यं लडाद्यन्ते भावनायाः अवाच्यत्वं यत् प्रतिज्ञातं यच्च शीर्षकं गृहीत्वा अस्माभिः तत्र अध्ययनम् अध्यापनं च कृतं तत्र अवश्यमयं सिद्धान्तः स्वीकर्तव्यः यत् फलमपि धात्वर्थः व्यापारोऽपि धात्वर्थः। यदि उच्येत फलं धात्वर्थः नाङ्गीक्रियते केवलं व्यापारः एव धात्वर्थः स्वीक्रियते तत्रापि दोषः। क्रियो अकर्मकतापत्तेः नहि यत्नोऽर्थीष्यते इति अयं दोषः न केवलं व्यापारावाचकत्वे किन्तु फलावाचकत्वेपि अयं दोषः आगच्छति। यदि फलस्य धातुवाच्यत्वं नाभ्युपेयते व्यापारमात्रं धात्वर्थः स्वीक्रियते तदा त्यजि गम्योः पर्यायतापत्तिः स्यात्। कथं
त्यज धातोः विभागानुकूल व्यापारः, गम धातोः संयोगानुकूल व्यापारः। यदि संयोग रूपम फलम विभाग रूपम फलम त्यज गम धातोः वाच्यम न स्यात् तर्हि व्यापारः तु स एव। येन व्यापारेण संयोगः आगच्छति तेनैव व्यापारेण विभागः आगच्छति, येन व्यापारेण विभागः जन्यते तेनैव व्यापारेण संयोगः अपि जन्यते। तर्हि व्यापारवाचकत्वं सामान्यं तयोः विद्यते इति कृत्वा व्यापारवाचकत्वाविशेषात् त्यजिगम्योः पर्यायत्वम् आगच्छेत्। तस्मात् केवलं क्रियोऽकर्मकतापत्तेः न हि यत्नोऽर्थी इष्यते इति यत्न शब्दस्य अर्थः व्यापारः अपि न कर्तव्यः, फलमात्रमपि न कर्तव्यं, व्यापारमात्रमपि न कर्तव्यं, फलानुकूलव्यापारः इति अवश्यं स्वीकर्तव्यः। यदि केवलं व्यापारः अर्थः स्वीक्रियते तर्हि सर्वेषां धातूनां व्यापारवाचकत्वाविशेषात् सकर्मकत्वं वा स्यात् अकर्मकत्वं वा स्यात् तर्हि सकर्मकत्व अकर्मकत्वापि व्यवस्था तत्र उच्छिन्ना पुनरपि स्यात्। तस्मात् एवं नाङ्गीकर्तव्यम्। एतावता सर्वैरेव इदं ध्येयं यत् वैयाकरणैः लणाद्यन्ते भावनायाः सूचीकटाः न्यायेन यद् व्यापारवाच्यत्वं धातोः प्रसाध्यते युक्त्या तत् सर्वथा समीचीनं। समग्रस्यापि विषयस्य सारतत्वम् इदमेव अस्ति यत् सारतत्वं मया भवतां पुरतः उपस्थापितम्। अन्ते तत्र अनेके विषयाः उद्भावनीयाः सन्ति, किन्तु सर्वेष्वपि विषयेषु इदमेव तत्र तात्पर्यं भवति यत् व्याकरणमतं सर्वथा समीचीनं मतम्। अनेनैव मतेन लकारव्यवस्थापनेन वाक्यप्रयोगः प्रचलति, लोकव्यवस्था च प्रचलति। तस्मात् अवश्यं व्याकरणमतं सर्वैः स्वीकार्यम् इति संक्षिप्य विषयस्य गाम्भीर्यञ्च उपस्थाप्य सर्वान् उपस्थितान् छात्रान् अन्यान् धन्यवादम् अहं वितरामि। धन्यवादाः।